Right. Recording. विनाक्षरसमां न्यायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सूत्रम् वयम् अग्रे गच्छामः। इदानीं सूत्रसङ्ख्या 2128। अहं किञ्चित् पश्यामि, अद्य कदाचित् एक 10 निमेषम् अग्रे गच्छति चेदपि अहं पश्यामि अद्य वयम् एतत् समापयामः इति मन्ये। 2128 सूत्रमस्ति। अव्यक्तानुकरणात् द्यजवरार्धाद् अनितौ डाच् इति अग्रिमं सूत्रम्। अव्यक्तानुकरणात् द्यजवरार्धाद् अनितौ डाच्। पदच्छेदः अव्यक्तानुकरणात् द्यजवरार्धात् अनितौ डाच् इति पदच्छेदः। तत्र एवमस्ति, द्व्यच् भवेत्, न तु ततो न्यूनम् इति। तदेव द्व्यच् अवरार्ध इति। द्व्यच् यदि द्व्यच् इति अवरम् इत्युक्ते न्यूनम् इत्यर्थः। द्व्यच् अवरं न्यूनं, न तु ततोपि न्यूनम् इति। तत्र वस्तुतः अनेकाच् इति वक्तुं सरलमस्ति। मिनिमम् द्व्यच् भवति, ततोपि न न्यूनं भवेत् इति। तदेव द्व्यच् अवरार्धम् अवर इति। द्व्यच् न्यूनं, मिनिमम् द्व्यच् भवेत् इति। एतावत् द्व्यच् अवरम् इति करणापेक्षया अनेकाच् इति करणं सरलम्। अर्थात् मिनिमम् अच् द्वयं स्यात्, तादृश प्रातिपदिकम् इत्यर्थः। तादृश शब्दः द्व्यच् अवरं न्यूनं, न तु ततोपि ततः न्यूनम्। अनेकाच् इति यावत् तादृशम् अर्धं यस्य, तस्य शब्दस्य अर्धम्, अतः तत्र अर्धभागः भवति खलु, तत्र तस्य अनेकाच् भवति। अर्थकारणं तत्र वयं जानीमः, तत्र सर्वत्र एक क्रियापदं भवति न, एतादृश यदा करोति वा भवति वा इत्यादिकं भवति। तेन कारणेन तस्य पूर्वम् अर्धभागः, सः अर्धभागः मिनिमम् तत्र अच् द्वयं भवति। तर्हि तादृशम् अनन्तरम् अव्यक्तानुकरणः शब्दः। अव्यक्तानुकरणम् इत्युक्तं तत्र यत्र वर्णे, यत्र ध्वनौ अकारादयः वर्णविशेषाः न विद्यन्ते, सः अव्यक्तः ध्वनिः। यदा वयं वदामः खलु, यदा नदीनां प्रवाहः अथवा किमपि पतति इत्यादि भवति। यदा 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 वयं जानीमः, किं वदामः, अत्रत्य उदाहरणानि पश्यन्तु। पटपटा करोति, पटपटा करोति इत्यादि। पटपटा करोति, खरट् खरट् करोति, खरट् खरडा करोति। तर्हि तादृश तत्र वस्तुतः किं नास्ति, तत्र अकारादयः वर्णविशेषाः न भवन्ति। यदा भवतः अलमारी मध्ये पात्राणि सन्ति, भवन्तः अलमारी उद्घाटयन्ति, तर्हि तानि पात्राणि पतन्ति, ध्वनिः भवति, परन्तु वर्णाः न सन्ति, तत्र वर्णविशेषाः न भवन्ति। तादृश ध्वनि यदि भवन्तः तत्र अनुकरणं कुर्वन्ति, यदा यदा फटाका भवति क्रैकर्स्, तस्य ध्वनिः इति वदति, पटपटा इति वदति, टपटपा इति वदति, किमपि वदति, तदेकैकस्य एकैकत्र। यदा एवं यत्र वयं शब्दानाम् अनुकरणं कुर्मः, यदा नदी प्रवाहः, तस्य यदा एका ध्वनिः भवति, तर्हि तस्य ध्वनिं वयम् अनुकरणं कुर्मः, तर्हि केचन वर्णाः तत्र योजयन्ति। तर्हि एवमेवं यदा एवमेवं
यत्र अव्यक्तानुकरणं भवति तर्हि अव्यक्तानुकरणम् इत्यस्य विवरणमस्ति यत्र ध्वनौ अकारादयः वर्णविशेषाः न व्यज्यन्ते सः अव्यक्तध्वनिः तस्य अनुकरणम् अव्यक्तानुकरणम् इति अस्ति तस्य अनुकरणम् अव्यक्तानुकरणम् इति तत्र मनोरमायाम् अस्ति एतत् सर्वं तत्र पश्यतु अत्र अस्ति यत्र ध्वनौ अकारादयः वर्णविशेषाः न विद्यन्ते सः अव्यक्तः ध्वनिः तस्य अनुकरणम् अव्यक्तानुकरणम् इति तर्हि तत्र पुनः एकं विवरणम् उक्तं तर्हि द्वच्छ अवरं न्यूनं न तु न्यूनम् अनेकाचिति यावत् तादृशम् अर्थं यस्य तस्मात् डाच् स्यात् कृभ्वस्तिभिः योगे डाच् इति प्रत्ययः अत्र विधीयते डाच् प्रत्यय विधायकं सूत्रमेतत् प्रत्ययः डाच् इति विधीयते कस्मात् विधीयते द्व्यच्तः न्यूनं न भवेत् तादृश प्रातिपदिकं भवेत् अर्धभागः तदनन्तरं पुनः किं न भवेत् तत्र अव्यक्तानुकरणं भवेत् तर्हि अव्यक्तानुकरणात् द्व्यजवरार्धात् अनितौ इति न परे भवति इति प्रयोगः तत्र न स्यात् अनितौ इति उक्तम् अनितौ इत्युक्ते न इति परे इति तत्र न स्यात् तादृशशब्दस्य किं भवति तस्मात् तादृशशब्दात् कृप् हस्तिभिः योगे किं भवति डाच् इति प्रत्ययः भवति डाच् इति प्रत्ययः भवति डाच् प्रत्ययः भवति तर्हि तत्र एवमेवं सूत्रार्थं भवति तत्र तदनन्तरं तत्र एवमस्ति एकनिमेषः पश्यतु तथा च अनेकाच्कभागयुक्तात् अव्यक्तानुकरणात् शब्दात् कृभ्वु अस्ति योगे डाच् स्यात् इति फलितं तत्र मनोरमायां तत्र सर्वं मिलित्वा एक समन्वयरूपेण एवमस्ति पश्यतु एकवारम् अत्र कृभ्वु अस्ति इति मण्डूकप्लुत्यानुवर्तते तथा च पश्यतु एतद्वाक्यम् अनेकाच्कभागयुक्तात् अव्यक्तानुकरणात् शब्दात् कृभ्वु अस्ति योगे डाच् स्यात् इति फलितम् इति अस्ति तर्हि तत्र एवं तत्र सूत्रार्थः भवति तत्र अनेकाच् भवति अर्धभागः तदनन्तरम् अनेकाच्कभागयुक्तं भवेत् तदनन्तरम् अव्यक्तानुकरणं स्यात् कृभ्वु अस्ति योगः स्यात् तर्हि तत्र डाच् प्रत्ययः तस्मात् भवति इत्यर्थः डाच् प्रत्ययः भवति तत्र अथ पठशब्दात् पठ इति शब्दः पठत् शब्दात् अव्यक्तानुकरणात् डाचमुदाहरिष्यन् पठत् शब्दस्य द्विर्वचनम् आह तर्हि यत्र अनुकरणं भवति तत्र द्विर्वचनं भवति इति कश्चन नियमः अस्ति तत्र पश्यामः एकवार्तिकमस्ति तस्य कृते तत् पश्यतु डाचि विवक्षिते द्वे बहुलम् इति अस्ति यत्र डाच् भवति डाचि विवक्षिते द्वे बहुलम् इति वार्तिकम् तेन वार्तिकेण किं भवति तत्र डाच् यदि विवक्षा भवति तर्हि यत्र अग्रे डाच् इति प्रत्ययस्य विवक्षा अस्ति तर्हि डाचि विवक्षिते द्वे बहुलं द्वे भवति अर्थात् यदा तत्र अव्यक्तानुकरणस्य द्वित्वं भवति अव्यक्तानुकरणस्य द्वित्वं भवति अव्यक्तानुकरणस्य द्वित्वं भवति चेत् तत्र किं भवति डाच् इत्यस्य विवक्षा यत्र भवति तर्हि प्रायेण प्रथम प्रकृतिवाचीयस्य शब्दस्य द्वित्वं भवति इत्यर्थः द्वित्वं भवति चेत् पठत् इति शब्दः अव्यक्तानुकरणं पठत् इति अव्यक्तानुकरणं तस्य अग्रे डाचः विवक्षा अस्ति डाचः विवक्षा अस्ति इति कृत्वा तत्र किं भवति तस्य द्वित्वं भवति चेत् पठत् करोति इति भवति पठत् इति तत्र अव्यक्तानुकरणं तत्र अर्थ अच्युद्वयम् अस्ति तत्र पकारोत्तरकारः टकारोत्तरकारः तत्र अस्ति
तदनन्तरं पुनः अर्धभागः अस्ति पठत् इति अस्ति पठत् करोति तर्हि डाचः विवक्षा अस्ति अग्रे डाचः विवक्षा अस्ति इति कृत्वा द्वे भवति द्वे बहुलं प्रायेण द्वित्वं भवति चेत् तत्र किं भवति प्रायेण द्वित्वं भवति चेत् तत्र पठत् पठत् करोति इति भवति पठत् पठत् करोति इति भवति तदनन्तरं पुनः इतोपि एकं वार्तिकमस्ति नित्यम् आम्रेडिते डाचि इति वक्तव्यम् तत्र पररूप एकादेश विधीयमानं वार्तिकमस्ति नित्यम् आम्रेडितं नाम किमस्ति द्विरुक्ते परम आम्रेडितम् इति भवन्तः जानन्ति यत्र यत्र द्वित्वं भवति तर्हि तस्य परम आम्रेडितम् इति अस्ति तर्हि द्वौ स्तः तत्र तत्र अर्थात् तस्य परम आम्रेडितम् अर्थात् पठत् पठत् इति द्वयं तर्हि परं पठत् यदस्ति तस्य आम्रेडितसंज्ञा अस्ति पठत् पठत् इत्यत्र द्वितीयं यत् पठत् इति अस्ति तस्य परम आम्रेडितम् इति नियमानुसारं तस्य आम्रेडितसंज्ञा भवति आम्रेडिते परे आम्रेडिते डाचि इति वक्तव्यम् इति तत्र आम्रेडिते परे किं भवति तत्र पूर्वस्य तत्र किं भवति डाच् परग आम्रेडिते परे पूर्वस्य पूर्वपरयोः तत्र पूर्वपरयोः वर्णयोः पररूपम् एकादेशः स्यात् इत्यर्थः तदेव डाच् परं यदाम्रेडितं तस्मिन् परे पूर्वपरयोः वर्णयोः पररूपं स्यात् इति पठत् इति अपि अस्ति पठत् इत्यपि अस्ति तर्हि पूर्वपठत् इत्यस्य तकारः द्वितीयपठत् इत्यस्य पकारः तयोः स्थाने पररूप एकादेशः भवति पररूप एकादेशो नाम तत्र पकारः भवति प्रथम किमस्ति पूर्ववर्णः तकारः द्वितीयवर्णः पकारः पठत् इत्यस्य तकारः द्वितीयपठत् इत्यस्य पकारः इति वर्णद्वयं तत्र पररूपम् एकादेशः तत्र पररूपं नाम द्वितीयपठत् इत्यस्य पकारः पररूपं भवति तर्हि पठत् इत्यस्य तकारः न श्रूयेत पुनः तर्हि किं भवति पठपठत् इति भवति पठपठत् इति भवति पठपठत् इति भवति पठपठत् करोति तस्मात् पुनः डाच् तर्हि पूर्वं किमस्ति प्रथमं किमस्ति पठत् पठत् करोति पठत् पठत् इति शब्दं करोति इत्यर्थः पठत् पठत् करोति डाच् डाच् यदा भवति ततः पूर्वमेव द्वित्वं भवति तर्हि पठत् पठत् करोति इति द्वित्वं भवति पठत् पठत् डाच् करोति तदनन्तरं डाचि विवक्षिते द्वे बहुलम् अभवत् पठत् पठत् करोति पठत् पठत् डाच् डकार चकारयोः लोपः आ इति अवशिष्यते पठ पठत् आ करोति पठ पठत् पठत् आ करोति नित्यमाम्रेडिते डाचि इति वक्तव्यम् इति वार्तिकेन पररूप एकादेशः तर्हि किं भवति पठ पठत् करोति पठ पठत् आ करोति पठ पठत् आ करोति डित् अस्ति इति कृत्वा टिलोपः भवति पाठ पाठ आ करोति अत् इत्यस्य लोपः भवति पठत् इत्यस्य अत् इति टि टि लोपः भवति पाठ पाठ आ करोति मिलित्वा पठ पठा करोति इति रूपं भवति पठ पठा करोति इति भवति तथा रूपं भवति पठत् पठत् करोति पठत् पठत् डाच् करोति पठत् पठत् आ करोति डाच् इत्यस्य अनुबन्धलोपे तदनन्तरं पुनः पूर्वरूप पररूप एकादेशे पठ पठत् आ करोति टिलोपे पठ पठ
आकरोति मिलित्वा पटपटा करोति इति सिद्धरूपे इति रूपसिद्धिः भवति। रूपसिद्धं तत्र पटपटा करोति इति श्रोतुं तत्र बहु एतादृश बहवः शब्दाः भवन्ति भाषायाम्। अव्यक्तानुकरणम् इति अहमिदानीमेव तत्र एकं पाठयित्वा आगतवान्। कीच् करोति इति शब्दः। कीच् करोति इति कीच् करोति इत्युक्ते किमस्ति? कीच् करोति इत्युक्ते मर्कटाः वानराः भवन्ति। रामटेक् परिसरे तु बहु आवश्यकम् एतस्य कीच् करोति इति मर्कटानां यः ध्वनिः तस्य अनुकरणं। मर्कटाः कीच् कुर्वन्ति। मर्कटाः कीच् कुर्वन्ति इत्युक्ते तादृश किच् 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 इति ध्वनिम् उत्पादयन्ति। तेषां ध्वनेः अव्यक्तानुकरणं कीच् करोति इति। मर्कटाः कीच् करोति। तर्हि अस्तु, एवं बहवः शब्दाः। वयं पूर्वम् एवं पठितवन्तः समासप्रकरणे कुत्र टिरुटिरा करोति। कर्णे टिरुटिरा इति शब्दं वयं पठितवन्तः। कर्णे टिरुटिरा करकर इति वदति। तर्हि करकरा करोति। भवन्तः तत्र एवं नियमः नास्ति। भवन्तः यदा अनुकरणं कुर्वन्ति तेन सह करोति इति योजनीयं, तावदेव। अनुकरणम् एकैकस्य भिन्नं स्यात्। अव्यक्तानुकरणादिति किमर्थं? तत्र अव्यक्तानुकरणं भवति। स्पष्टं वर्णः स्पष्टप्रयोगः भवति चेत् तत्र अयं नियमः नास्ति। तत्र अयं नियमः नास्ति। यदा पश्यतु, ईषत् करोति, ईषत् करोति, ईषत् करोति इत्यत्र किमस्ति? ईषत् करोति इत्यत्र तत्र स्पष्टता अस्ति। ईषत् इति स्पष्टः प्रयोगः, तत्र अव्यक्तानुकरणं नास्ति। तेन कारणेन अयं नियमः अत्र न भवति। द्व्यच्छवरार्धाद् इति किमर्थम् इति, अर्थात् मिनिमम् अच् द्वयम् आवश्यकं तत्र। श्रत् करोति इति उदाहरणं, प्रत्युदाहरणं। श्रत् करोति, श्रत् करोति इत्यत्र किमस्ति? श्रत् इति शब्दं करोति, श्रत् इति शब्दं करोति। तत्र अव्यक्तानुकरणमस्ति, परन्तु तत्र एक एव अच् अस्ति। एक एव अच् अस्ति इति कृत्वा अत्रापि अयं नियमः न भवति। श्रत् करोति इत्यत्र न भवति। अवर इति किमर्थम्? अवर इति किमर्थम्? अवर इति न्यूनं द्वच् भवति, न्यूनं द्वच् भवति। तस्मात् ततोपि अधिकमस्ति चेदपि भवति। मिनिमम् वर्णद्वयं, स्वरद्वयम् इति तस्य आशयः। अवर इत्युक्ते तस्य ततोपि न्यूनं भवति चेत् न भवति। किं भवति? किमान् इति भवन्तः वदन्ति खलु, किमान् मिनिमम्। तत्र अवर इति अर्थं ततोपि अधिकं भवति चेत् चलति। तेन कारणेन तत्र प्रत्युदानं खरड् खरडा करोति, खरड खरडा करोति इति अस्ति। खरड खरडा करोति इत्यत्र किमस्ति? तत्र खरड खरडा करोति इत्यत्र तत्र अस्ति, अर्थात् त्रपट त्रपटा करोति, खरड खरडा करोति इत्यत्र सर्वत्र किं भवति? अच् अधिकं भवति। अच् अधिकं भवति इति कृत्वा तत्र चिन्ता नास्ति। तदनन्तरं पुनः किमस्ति? किमस्ति अग्रे? अनेकाचः इत्येव सूत्रयितुम् उचितम्। आचार्यस्य मतमस्ति। तत्र द्व्यच् अवरम् इति किमर्थं करोति? तत्र अनेकाच् इति वक्तुं शक्यते खलु, तदेव उचितम् इति सिद्धान्तकौमुदीकारस्य मतम्। एवं द्व्यच् इति कृत्वा पुनः तद् अवरम् इति पुनः समासः, एतत् सर्वम् अपेक्षया अनेकाचः इति सूत्रयितुं सरलम् अस्ति इति। एवं हि डाचि परसप्तम्येव द्वित्वे सुवच इति अवधेयम्। एवं हि डाचि इति परसप्तम्या एव तत्र द्वित्वे सुवच इति अवधेयम् इति तदपि उक्तं। तत्र डाच् यदा भवति तदनन्तरं द्वित्वं करणं किञ्चित् इतोपि उचितमासीत् इति कथनम् आचार्यस्य। एवं डाचि इति परसप्तम्येव तत्र परसप्तमी योग्यमासीत्। डाचि विवक्षिते इति करणापेक्षया डाच् परे इति करणं किञ्चित् सरलमासीत् इति सुवच इति अवधेयम्। यदा वार्तिककारः किम् उक्तवान्? वार्तिककारः प्रथमं पठत् करोति,
तदनन्तरं यदि डाचः विवक्षा अस्ति चेत् द्वित्वम् इति उक्तवान्। एवं विवक्षा किमर्थं गन्तव्यं? डाच् करोतु अनन्तरं डाचि परे द्वित्वं भवति इति कारणं सरलम् इति तस्य आशयः, सिद्धान्तकौमुदीकारस्य आशयः। तत्र विवक्षायाम् इति उक्तमस्ति, अर्थात् इदानीं डाच् नास्ति, पठत् करोति, परन्तु भवतां मनसि विवक्षा अस्ति, अग्रे अहं किं करोमि इति, डाच् प्रत्ययं करोमि इति, तर्हि भवन्तः इदानीं पठत् करोतु इति तत्र विवक्षार्थः उक्तः। तदपेक्षया यदि डाच् परे अस्ति तर्हि द्वित्वं भवति इति करणीयं सूचम्। अनितौ किम्? अनितौ किम्? अनितौ किम् इत्यस्य इति न भवेत्। तत्र इति भवति चेत् न भवति एतत्। यदा पट् इति करोति, पट् इति करोति, पट् इति करोति, तत्र इति शब्दः आगतः। इति शब्दः आगतः चेत् अयं नियमः नास्ति, तत् प्रत्युदाहरणमस्ति। पट् इति करोति, तत्र इति शब्दस्य प्रयोगः अस्ति। सूत्रे अनिति इति दत्तमस्ति, इति विहाय इति न भवेत्, तर्हि तत्र पठिति इति तावदेव। कृञः द्वितीय तृतीय शम्भ बीजात् कृशौ। एवमस्ति। शैत्यमस्ति किञ्चित्। कृञः द्वितीय तृतीय शम्भ बीजात् कृशौ इति तत्र एवं द्विपदं सूत्रं। द्वितीय तृतीय शम्भ बीजात् कृशौ कृञः त्रिपदं सूत्रं डाच् इति अनुवर्तते, डाच् इति अनुवर्तते। तद्विधाः ज्ञाप्रातिपदिकात् इत्यादिकं। द्वितीयादिभ्यः द्वितीयशब्दः तृतीयशब्दः शम्भशब्दः बीजशब्दः इत्येतेभ्यः द्वितीयादिभ्यः डाच् स्यात् कृञः एव योगे कर्षणे अर्थे। यत्र कृषि कृषि कर्षणमर्थः भवति, तत्र कर्षणार्थः यत्र भवति तत्र द्वितीयादिभ्यः डाच् स्यात्। कृञः एव योगे, कृभ्वस्ति योगे इति नास्ति, कृञः एव योगे, भू अस् नास्ति। द्वितीयादिभ्यः डाच् स्यात् कृञः एव योगे कर्षणे अर्थे। बहुलोक्तेः अव्यक्तादुकरणाद् अन्यस्य डाचि न द्वित्वम्। अर्थात् तत्र बहुलोक्ति अस्ति, तत्र प्रायेण इति उक्तमस्ति। तेन कारणेन यत्र अव्यक्तानुकरणाद् अन्यत्र, यत्र अव्यक्तानुकरणं विहाय अन्यत्र सामान्यतः डाचि द्वित्वं न भवति, डाच् प्रत्यये परे द्वित्वं न भवति, सर्वत्र तथा न भवति इति आशयः। द्वित्वं न भवति कारणं तत्र बहुलम् इति बहुलग्रहणेन डाचि बहुलं द्वे भवतः इति बहुलग्रहणात् अव्यक्तानुकरणस्यैव डाचित्वम् इति तत्र अव्यक्तानुकरणविषये तेन सह तत् उक्तं, न तु तदन्यस्य इति मनोरमा, न तु तदन्यस्य इत्यर्थः। तत्र एवमस्ति। तेन तदा आचार्यस्य विवरणमस्ति, अन्यथा बहुलग्रहणेन भवन्तः एवं न कुर्वन्तु, अत्रापि द्वित्वं भवति इति न चिन्तयन्तु इति आचार्यः तत्र अव्यक्तानुकरणरूपेण नियमितमस्ति तदिति। द्वितीयं तृतीयं कर्षणं करोति इति, द्वितीयं कर्षणं करोति अथवा तृतीयं कर्षणं करोति इत्यर्थे द्वितीया करोति तृतीया करोति इति प्रयोगः। द्वितीया करोति केवलं कर्षणम् इति, द्वितीया करोति इति कोऽपि वदति तर्हि सः क्षेत्रे द्वितीयवारं कर्षणं करोति इत्यर्थः। तृतीया करोति इत्युक्ते सः क्षेत्रे तृतीयवारं कर्षणं करोति इत्यर्थः। तस्मिन्नेव अर्थे अयं प्रयोगः भवति डाच्। तर्हि द्वितीया करोति इति प्रयोगः। द्वितीयशब्दात् अस्मिन् अर्थे डाच्, द्वितीयशब्दात् यदा हलः अस्ति खलु, यदा
हलं चालयति इत्यर्थः द्वितीयवारम् इति द्वितीया करोति द्वितीयवारं कर्षणं करोति तृतीया करोति इत्युक्ते तृतीयवारं कर्षणं करोति इत्यर्थः तत्र तदस्ति तत्र डाच् भवति द्वितीया डाच् द्वितीया आ द्वितीय टिलोपः द्वितीय आ द्वितीया एवमेव तृतीया शम्बा करोति इति अस्ति शम्बा शब्दस्य प्रतिलोमे इत्यर्थः अनुलोमकर्षणमपि अस्ति प्रतिलोमकर्षणमपि अस्ति एवं उभयदापि भवति खलु यदा क्षेत्रे अनुलोममपि कर्षति पुनः प्रतिलोममपि कर्षति शाम्बशब्दस्य अर्थः प्रतिलोमम् इत्यर्थः शम्बशब्दः प्रतिलोमे इत्युक्ते अनुलोमं कृष्टं क्षेत्रं पुनः प्रतिलोमं कर्षति इत्यर्थः अनुलोमं कृष्टं क्षेत्रं पुनः प्रतिलोमं कर्षति शम्बा करोति इति वदति तस्य किं वदति शम्बा करोति इत्युक्ते अनुलोमं कृष्टं क्षेत्रं पुनः प्रतिलोमं कर्षति एवमेव शम्बशब्दात् डाच् एवमेव भवति टिलोपः इत्यादि बीजेन सह कर्षति इत्यर्थे बीजा करोति बीजेन सह कर्षति इति बीजा करोति बीजशब्दः बीजं स्थापयित्वा पुनः कर्षणं करोति यदा बीजं स्थापयति बीजेन सह कर्षणं करोति इति बीजा करोति संख्यायाश्च गुणान्तायाः इति अग्रिमं सूत्रम् संख्यायाश्च गुणान्तायाः इति कृञः इति अनुवर्तते कृषौ इति अनुवर्तते डाच् इति अनुवर्तते कृञः कृषौ डाच् इति भवति तर्हि तत्र सूत्रार्थः किं भवति कृञः योगे कृषौ डाच् स्यात् संख्यायाः संख्यावाचकशब्दाः संख्यायाः च गुणान्तायाः इति अस्ति संख्यायाः संख्याशब्दः तस्य अन्ते गुणशब्दः अपि भवेत् संख्यायाः गुणान्तायाः च किं भवति संख्यायाः गुणान्तायाः संख्यायाः च कृञः योगे कृषौ डाच् स्यात् इत्यर्थः कर्षणार्थे कृञः योगे गुणान्त संख्या यथा द्विगुणं त्रिगुणम् इत्यादि शब्दाः तत्र संख्या अस्ति गुणशब्दोऽपि अस्ति द्विगुणं त्रिगुणम् इत्यादि शब्दाः भवन्ति तत् गुणान्तमस्ति संख्यावाचकमपि अस्ति संख्यापि अस्ति तादृशेभ्यः शब्देभ्यः कृञः योगे कर्षणार्थे डाच् स्यात् इति सूत्रार्थः उदाहरणं द्विगुणा करोति क्षेत्रम् इति अस्ति द्विगुणा करोति क्षेत्रम् द्विगुणा करोति इति प्रयोगः तत्र द्विगुण शब्दः द्विगुणशब्दात् डाच् द्विगुणा करोति इत्युक्ते किमस्ति तत्र कर्षणं वा तादृशं कार्यं द्विवारं करोति इत्यर्थः द्विगुणं क्षेत्रं करोति इत्यर्थः पूर्वोक्त प्रकारेण द्विगुणशब्दः आ टिलोपः द्विगुणा करोति इति रूपं भवति द्विगुणं कर्षणं करोति इत्यर्थः द्विगुणं कर्षणं करोति इत्यर्थः समयाद् च यापनायाम् इति अग्रिमं सूत्रम् समयात् च यापनायाम्
कृषौ इति नास्ति अत्र कृषिविषयः नास्ति कृञः इति अस्ति डाच् अस्ति कृञः इति अस्ति डाच् अस्ति तद्धिताः न्याप्रातिपदिकात् इत्यादिकं भवति तत्र सूत्रार्थः भवति तत्र समयशब्दात् यापनायां गम्यमानायां डाच् इत्यर्थः समयशब्दात् यापनायां गम्यमानायां यदा समययापनं करोति वयं सर्वदा कुर्मः खलु तत् विशेषतया अर्थबोधस्य आवश्यकता नास्ति शब्दः तु अर्थबोधः सम्यक् अस्ति कारणं समययापनमिति टैम् पास् तस्मिन् विषये वयं तु बहु पराक्रमशीलाः समययापनमिति तत्र पश्यतु समय तर्हि किं भवति समयशब्दात् यापनार्थे यदा सः समया करोति इत्युक्ते सः टैम् पास् करोति इत्यर्थः सः समया करोति अहं सर्वदा वदामि भवन्तः इदानीं पुनः एकवारम् इदानीं कृतन्तप्रकरणस्य आरम्भः 23 दिनाङ्कतः तावत्पर्यन्तं महान् समयः अस्ति व्यावहारिकान् शब्दान् चिन्वन्तु इतः तत्र व्यावहारिकाः शब्दाः एतादृशाः शब्दाः एतेषां प्रयोगः करणीयः अस्माभिः वयम् इदानीमपि संस्कृतेन सम्भाषणं कुर्मः तर्हि अरे सः टैम् पास् करोति इत्येव वदामः तत्र बुद्ध्या इदानीम् अग्रे अस्माभिः सः समया करोति इति वक्तव्यं समया करोति इति वक्तव्यं तदा एतस्य प्रयोगः प्रचलितः भवति अन्यथा प्रचलितः न भवति तर्हि मम भवतां सर्वेषाम् एक असैन्मेण्ट् अस्ति एतादृश व्यावहारिकशब्दानाम् अत्यन्तप्रचुरप्रयोगे यद्भवन्ति एतादृश टैम् पास् इत्यादि शब्दाः अत्यन्तं प्रतिदिनं वयं चतुर्वारं प्रयोगं कुर्मः टैम् पास् तु प्रतिवारं बहु कुर्मः कथयामः च तर्हि एतादृशशब्दाः भवन्ति तत्र किञ्चित् पश्यन्तु भवन्तः यदा भवताम् एतत् एतादृशशब्दानां यदि भवन्तः कुर्वन्ति तद् वयम् एक लिस्ट् कुर्मः अनन्तरं तद् सर्वत्र गणेषु सर्वत्र स्थापयामः अस्तु समया करोति कालं यापयति इत्यर्थः समयशब्दः समयशब्दात् डाच् समय एवं यथा पूर्वम् सपत्र निष्पत्राद् अतिव्यथने इति अस्ति अग्रिमं सूत्रम् सपत्र निष्पत्राद् अतिव्यथने सपत्रा करोति मृगम् तत्र एवमस्ति सपत्र शब्दः सपत्र निष्पत्रात् अतिव्यथने यत्र अतिव्यथा भवति अतिव्यथा इत्युक्ते अत्यन्तवेदना यत्र भवति तस्मिन् अर्थे अतिव्यथने किं भवति सपत्र निष्पत्रात् अतिव्यथने कृञः डाच् डाच् भवति सपत्र शब्दः सपत्र अनन्तरं निष्पत्र पश्यतु सपत्र शब्दस्य अर्थः कः इत्युक्ते सपत्रं करोति इत्युक्ते पत्रं नाम यदा शस्त्राणि अस्त्रं भवति खलु तदेव तत्र सपुङ्खशरप्रवेशेन यदा अस्त्राणाम् अन्ते यदा यत्र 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 अन्तिमभागः भवति अग्रभागः न अन्तभागे तत्र किमपि पत्रं वा पक्षीणां पक्षः वा यत्किमपि तत्र स्थापयति तदेव सपुङ्ख पुङ्खमिति उच्यते तस्य पुङ्खम् इति वदति पुङ्खम् इत्युक्ते तद् अन्तिमः भागः अस्त्रस्य यत्र वयं तत्र यः रज्जुः भवति तत्र स्थापयति तत् ज्या संस्कृते ज्या इत्युच्यते तत्र स्थापयति यदि मृगयार्थं गच्छति तत्र तावत्पर्यन्तं मृगस्य अन्तः गच्छति इति चेत् सपत्रा करोति इति वदति अर्थात् एकः अस्त्रं प्रयुक्तवान् तर्हि अस्त्रं मृगस्य शरीरं कियत्पर्यन्तं प्रविशति सपुङ्खपर्यन्तं प्रविशति पुङ्खपर्यन्तं प्रविशति चेत् सपत्रा करोति इति उच्यते तदेव सपुङ्खशरप्रवेशेन सपत्रं करोति इत्यर्थे सपत्रा करोति इति डाच् प्रत्ययः भवति सपत्रं करोति इति वदति
सपत्रा करोति इत्युक्ते कश्चन एकः अस्त्रं प्रेषितवान्, तदस्त्रं मृगस्य तदस्त्रस्य अन्तपर्यन्तं मृगस्य शरीरे प्रविष्टः इत्यर्थः। तदेव सपुङ्ख शरप्रवेशेन सपत्रं करोति। तत्र अतिव्यथा भवति, अतिव्यथा भवति खलु मृगस्य, तदेव अतिव्यथने इति। तर्हि सपत्र शब्दात् निष्पत्र शब्दात् अतिव्यथने अर्थे डाच् इति अर्थः सूत्रस्य। सूत्रार्थः मनोरमायाम् अस्ति। सपत्र शब्दात् निष्पत्र शब्दात् अतिव्यथने डाच् इति अर्थः। व्यथ ताडने इति। अतिक्रम्य वेदः अतिव्यथनं। लक्ष्ये शराः पतन्ति अनेन इति पत्रं। लक्ष्ये शराः पतन्ति अनेन इति पत्रं। शराणां पुङ्गगतो बर्हः। शराणां पुङ्गगतो बर्हः। शरस्य अन्ते यत् स्थापयति बर्हः, यथा पक्षिणां यत् किमपि स्थापयन्ति। निष्पत्र इत्युक्ते किमस्ति? निष्पत्र करोति इति एकम् अस्त्रं प्रेषितं, तदस्त्रं मृगे लग्नं मृगस्य अन्तः प्रविश्य बहिरायाति अपरस्मात् पार्श्वात्, तर्हि निष्पत्रा करोति इति वदति। कश्चन लघुमृगः, तर्हि तस्य एवम् अस्त्रप्रयोगेण अस्त्रस्य वेगेन तदस्त्रं शरीरान्तर्गतं गत्वा बहिरायाति तस्मिन् पार्श्वे, तद् निष्पत्रा करोति इति उच्यते। सपुङ्खस्य शरस्य अपरपार्श्वे निर्गमनात् निष्पत्रं करोति इत्यर्थः। निष्पत्रं करोति इत्यर्थः। निष्पत्रं करोति इत्यर्थः। तर्हि तत्र निष्पत्रं करोति इति शब्दात् डाच् प्रत्ययः भवति चेत् निष्पत्रं डाच् निष्पत्र डाच् निष्पत्र आ टिलोपः निष्पत्रा करोति इति अर्थः। तर्हि सपत्रा करोति इति नवीनः प्रयोगः, निष्पत्रा करोति इति अपरः प्रयोगः। अहं पश्यामि एतत् प्रयोगद्वयमपि किञ्चित् नूतनमेव अस्ति। सपत्रा करोति, निष्पत्रा करोति इत्यादि। अग्रे एतदपि बहु आवश्यकं, बहु अत्यन्तं प्रयोगः। यदा वयं दाडिमफलम् आनयामः गृहे, अनारं तद् निष्कासयति, तर्हि तस्य कृते कः शब्दः? यदा तद् निष्कासनस्य कृते निष्कासनम् इति प्रयोगः, तद् केवलं वयम् अस्माकं हस्ते अन्यशब्दः नास्ति इति कृत्वा वयं प्रयोगं कुर्मः। तस्य कृते अस्ति निष्कुला करोति इति शब्दः। दाडिमं निष्कुला करोति। यदा निष्कुला करोतु इति एकदाडिमफलं दत्वा निष्कासयतु इति वदति चेत् सः अर्थः न भवति। तस्य अन्तः किं भवति? निर्गतं कुलम् अन्तरवयवानां समूहः यस्मात् इति बहुव्रीहेः डाच्। तत्र निष्कुला करोति इति। निष्कुला करोति निष्क्रयणम्। अर्थात् पश्यतु, निष्कोषणम् इति अस्ति तस्य। निष्कोषणं नाम किमस्ति? अन्तर्गत अवयवानां बहिः करणम् इति निष्कोषणम् इति शब्दः। निष्कोषणम् इति शब्दः अन्तर्गत अवयवानां किं बहिः करणं। निष्कुला करोति, निष्कुला करोति दाडिमम्। निर्गतं कुलं यस्मात्, निर्गतं कुलं यस्मात् इति बहुव्रीहि। अहम् एकं वक्तुं विस्मृतवान् तत्र पूर्वं। तत्र एतदस्ति खलु, तत्र यत्र नास्ति अतिव्यथने इति किमर्थम् उक्तम् इति सूत्रे। अतिव्यथने इति तस्य दलप्रयोजनम् आसीत्, अहं विस्मृतवान्। सपत्रं निष्पत्रं वा करोति भूतलं। तत्र भूतलम् इति प्रयोगः। भूतले किं भवति? व्यथा नास्ति खलु। भूतले तत्र अस्त्रप्रयोगः कृतः, तत्र व्यथा नास्ति। तेन कारणेन तत्र तु अयं नियमः न भवति। तत्र सपत्रा करोति भूत वा निष्पत्रा करोति भूतलम् इति प्रयोगः न भवति। अस्तु, निष्कुला करोति इति।
निष्कुला करोति इति तत्र इदानीं शब्दः आगतः। अन्तस्थ अवयवानां बहिरानयनम् इति तत्र तस्मिन् अर्थे किं भवति? निष्कुला शब्दात् किं भवति? डाच् प्रत्ययः भवति। कृञः डाच् अनुवृत्ति। तर्हि निष्कुलशब्दात् डाच्, आकारः टिलोपः निष्कुला करोति इति निर्गतं कुलम् अन्तरवयवानां समूहः यस्मात् इति बहुव्रीहे डाच्। सुखप्रियादानुलोम्ये इति अग्रिमं सूत्रम्। सुखप्रियादानुलोम्ये कृञः इति अनुवर्तते, डाच् इति अनुवर्तते। कृञः इति अनुवर्तते, डाच् इति अनुवर्तते। सुखशब्दात् प्रियशब्दात् च आनुलोम्ये गम्ये डाच् स्यात् इत्यर्थः। आनुलोम्ये गम्ये अनुकूलता, आनुलोम्यं नाम अनुकूलता, अनुकूलाचरणम् इत्यादि अर्थः। यदा सुखा करोति इति वाक्यं शब्दः, सुखा करोति प्रिया करोति इत्युक्ते अनुकूल आचरणेन आनन्दयति इत्यर्थः। सुखा करोति प्रिया करोति गुरुम् इति सूत्रार्थः मनोरमायाम् अस्ति, पश्यतु। सुखशब्दात् प्रियशब्दात् च आनुलोम्ये गम्ये डाच् स्यात् इत्यर्थः। आराध्य गुर्वादि चित्तानुवर्तनम् आनुलोम्यम्, आराध्य गुर्वादि चित्त अनुवर्तनम् आनुलोम्यम् इति। यदा यः आराध्या भवति, गुरुः भवति, तेषां चित्तस्य अनुवर्तमानम् आनुलोम्यम्। सुखा करोति प्रिया करोति गुरुम् इति चित्तानुवर्तनेन गुरुं सुखसम्पन्नं प्रियसम्पन्नं च करोति इत्यर्थः। चित्तानुवर्तनेन गुरोः इच्छानुसारं वर्तनेन गुरुं सुखसम्पन्नं प्रियसम्पन्नं च करोति इत्यर्थः। तदेव अनुकूल इति शब्देन, अर्थात् सुखप्रियादानुलोम्ये इति प्रक्रिया। तत्र कथमस्ति? सुखं करोति प्रियं करोति इति अस्ति। सुखा करोति प्रिया करोति। सुख अनन्तरं प्रिय शब्दद्वयं डाच् आकारः भवति। यत् पूर्वं यदुक्तं तदेव सर्वम् अत्र। दुःखात् प्रातिलोम्ये अत्र अनुकूलार्थे भवति। यदि दुःखशब्दात् प्रतिलोमे अर्थे डाच् भवति। दुःखा करोति इति अनुकूलता नास्ति खलु, प्रतिकूलता अस्ति खलु। दुःखा करोति इति अनुकूलता नास्ति, दुःखा करोति इति प्रतिकूलता भवति। तस्मात् दुःखात् प्रातिलोम्ये आराध्य प्रतिकूलाचरणं प्रातिलोम्यं। मनोरमा। आराध्य प्रतिकूलाचरणं प्रातिलोम्यम्। तर्हि अत्र प्रातिलोम्यर्थे स्पष्टं दुःखा करोति स्वामिनं पीडयति इत्यर्थः। दुःखा करोति स्वामिनं विपरीतार्थः, विपरीताचरणं। तत्र दुःखशब्दः करोति, दुःखशब्दात् डाच् टिलोपः दुःख आ दुःखा करोति इति प्रयोगः। दुःखा करोति इति प्रयोगः।
शूलात् पाके शूला करोति मांसं शूलेन पचति इत्यर्थः। यदा वयं जानीमः, यदा कुत्रचित् सिनेमा मध्ये इत्यादिकं दृश्यते, यदा शूले मांसम् आरोप्य तत्र अग्नेः पुरतः स्थापयित्वा पाकं कृत्वा खादन्ति, तत्र आटविकाः अधिकतया। आधुनिककाले तत् फैशन् भवति। पुरातन वस्तुतः आटविकप्रवृत्तिः अस्ति, आटविकानां प्रवृत्तिः यत्र अपरिष्कृताः जनाः कुर्वन्ति। तत् पूर्वम् आसीत्, इदानीं परिष्कृताः जनाः तत् फैशन् अस्ति, तत् सर्वं करोति। एवमस्ति। यदा पुरातनजनाः वनेषु यदा विचरन्ति सर्व नाममात्रवस्त्रधारिणः अल्पवस्त्रधारिणः तेषां नासीत्, तत् पुनः फैशन् भूत्वा नाममात्रवस्त्रधारिणः व्रजन्ति, तदिदानीं फैशन् भवति। पुरातनजनाः किं भवन्ति, यदा कदाचित् गृहे यदा किञ्चित् वस्त्राणि किञ्चित् किं भवति तस्य भग्नानि भवन्ति अथवा तद् पुरातनवस्त्रेषु भवति, तदपि धरन्ति, तद् दारिद्र्येण वा केनापि कारणेन। आधुनिककाले तदपि फैशन् अस्ति, भग्नानि वस्त्राणि धरन्ति इति, तद् फैशन् अस्ति। इदानीं तस्य मूल्यम् अधिकम् अस्ति इति फैशन्। उत्तमवस्त्रापेक्षया यदा फटा हुआ कपड़ा तस्य मूल्यम् अधिकम् अस्ति। हो सत्यं, मम पुत्री धरति स्म, अहं पृष्टवान् भवती एतावत् दारिद्र्यम् अभवत् वा इति अहं पृष्टवान्। माता पिता प्रोफेसर्स्, परन्तु मम पुत्र्याः वस्त्रं फटा हुआ जीन्स् धरति स्म। अहं पृष्टवान्, भवती किमर्थम् एवं दरिद्रा इव गच्छति, तर्हि एतत् इदानीं फैशन् अस्ति इति सा उक्तवती। धन्योऽस्मि इति अहम् उक्तवान्। एवं कालः। तर्हि शूलात् पाके इति अस्ति, शूला करोति, तत्र एवमस्ति, शूला करोति इति अस्ति। अस्तु, तत्र करोति इति अत्र पाके वर्तते, अत्र करोति इति पाके वर्तते इति अस्ति। अर्थात् अत्र करोति हि पाके वर्तते, शूलात् पाके, पाकार्थे शूलशब्दात् करोति इति कृञः योगे डाच् भवति इत्यर्थः। अस्तु, शूलेन पचति इत्यर्थः, स्पष्टमस्ति तत्। शूला करोति, शूलशब्दात् डाच्, शूलेन पचति। सत्यादशभते इति अग्रिमं सूत्रम्। सत्याद् अशभते, सत्याद् अशभते इत्यर्थः। सत्यमिति शब्दार्थेऽपि भवति, अशब्दार्थेऽपि भवति, केवलं स्टेट्मेंट भवति सत्यम् इति। परन्तु सत्यम्, अहं सत्यं करोमि इति वदति, तत् शब्दं भवति, तत्र तथा अर्थः नास्ति। अशपते अर्थे सत्यशब्दात् कृञः डाच्, तत्र किमस्ति, डाच् इति। सत्या करोति, यदा रत्नादिद्रव्यजातम् इत्यर्थः। सत्यशब्दः अत्र तथ्ये वर्तते, तथ्यं दर्शयति, यदा अस्ति तद् दर्शयति सत्यम् इति। यदा वयं वदामः खलु सत्यं सत्यम् इति वयं वदामः खलु, यदा कोऽपि वदति किम्, अरे सत्यमस्ति एतत् इति, सत्यमस्ति इत्यस्य कः अर्थः, तथ्यमस्ति इति एतत्। यदा यदा कोऽपि वदति वयं सत्यं सत्यं ठीक है सत्यमस्ति तत् इत्युक्ते तत्र शब्दं किमपि नास्ति, तत्र केवलं किमस्ति, तत् तथ्यमस्ति, भवता उक्तं सम्यक् अस्ति इत्यर्थे स वदति। सत्या करोति इति। सत्यं तथ्य मृतं सम्यक् इति अमरः। सत्यं तथ्यं ऋतं सम्यक् इति पर्यायशब्दः। सत्यमपि पर्यायशब्दः, तथ्यं ऋतं सम्यक्। भवान् ऋतं कथयति इत्युक्ते भवान् सत्यं कथयति, तथ्यं कथयति इत्यर्थः। भवान् शपथं करोति इत्यर्थः नास्ति तत्र, तदेव अशपथ इति। क्रेतव्यमिति तथ्यं करोति इत्यर्थः। सत्या करोति भाण्डं वणिक्, सत्या करोति भाण्डं वणिक्, अर्थात् सत्या करोति अर्थात् मम एतावत् धनं दत्त्वा एतत् स्वीकरणीयमिति अस्ति, क्रेतव्यमिति तथ्यं करोति, मया एतत् क्रेतव्यमिति सः वदति, तथ्यं करोति, सत्या करोति इत्यर्थः। एतावदैव मूल्येन इदं क्रयणार्हं न अतः अधिकमूल्येन इत्येवं यथाभूतार्थं वदति इत्यर्थः। मनोरमायां पश्यतु, मनोरमायां पश्यतु। एतावतैव मूल्येन
इदं क्रयणार्थं किञ्चित् वस्तु रत्नजातं वा किमपि अस्ति पुरतः तर्हि एवमस्ति एतावदैव मूल्येन इदं क्रयणार्हं न अतः अधिकमूल्येन इत्येवं यथाभूतार्थं वदति इत्यर्थः यथाभूतार्थं वदति इत्यर्थः तर्हि सत्याकरोति इति भाण्डं वणिक् क्रेतव्यम् इति तथ्यं करोति इत्यर्थः शपथेतु सत्यं करोति विप्रः तत्र पश्यतु तत्र सत्याकरोति इति प्रयोगः न भवति सत्यं करोति विप्रः सत्याकरोति इति न भवति तत्र शपथमस्ति अहम् एवं करोमि इति सत्यं करोमि करोति अग्रिमम् अन्तिमं च सूत्रं किमस्ति मद्रात् परिवापणे इति अग्रिमं सूत्रं मद्रात् परिवापणे मद्रशब्दः मङ्गलार्थः इदानीं मङ्गलाचरणमस्ति अन्तिमं मद्रशब्दः मङ्गलार्थः परिवापणं नाम मुण्डनं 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 परिवापणं नाम मुण्डनं मङ्गलार्थं यः कोऽपि मुण्डनं करोति तर्हि किं भवति मद्रा करोति इति माङ्गल्यमुण्डनेन संस्करोति इत्यर्थः यदा यदा वयं एतद् भवति खलु यज्ञोपवीतसंस्कारः इत्यादिकं भवति यज्ञोपवीतसंस्कारादिकं भवति चेत् तत्र मुण्डनं करोति मरणकालेपि मुण्डनं भवति परन्तु तत् मुण्डनं माङ्गल्यं नास्ति माङ्गल्यम् इत्युक्ते यदा यज्ञोपवीतसंस्कारे वा तादृश अन्यकाले वा यत् करोति मङ्गलाचरणं माङ्गल्यं यत् भवति तद् माङ्गल्यमुण्डनं यत्र भवति तत्र मद्रशब्दः मङ्गलार्थः परिवापणं मुण्डनम् इति मद्रा करोति इत्यर्थः केशान्वपते इत्यादौ इति मङ्गलपर्यायार्थं मद्रशब्दः मङ्गलार्थः परिवापणं मुण्डनं मद्रा करोति माङ्गल्यमुण्डनेन संस्करोति इत्यर्थः डाच् प्रत्ययः एव भवति मद्रशब्दात् अत्र डाच् प्रत्ययः भवति सूत्रार्थः तु अत्यन्तं स्पष्टः इति कृत्वा पुनः विशेषेण किमपि न दत्तं मङ्गलार्थक मद्रशब्दात् मुण्डने वाच्ये कृ धातोः योगे डाच् प्रत्ययः स्यात् इति सूत्रार्थः मङ्गलार्थक मद्रशब्दात् मुण्डने वाच्ये मुण्डनं नाम परिवापणे वाच्ये मुण्डने वाच्ये कृ धातोः योगे डाच् स्यात् मद्र करोति इति मद्रा करोति इति डाच् भवति भद्रा चेति वक्तव्यम् इति वार्तिकम् भद्रा चेति वक्तव्यम् भद्रशब्दाय मद्रशब्दस्य एव भद्रशब्दादपि किं वक्तव्यं डाच् वक्तव्यं परिवापणे अर्थे इति भद्रा करोति इति प्रयोगः भद्रा करोति इति प्रयोगः अर्थः प्राग्वत् अस्यापि अर्थः पूर्ववत् यदा माङ्गल्यमुण्डनेन संस्करोति इत्यर्थः परिवापणे इति किं सूत्रे दलप्रयोजनं परिवापणार्थे एव अत्र डाच् भवति यत्र परिवापणार्थः नास्ति तत्र तु नास्ति तत्र तु मद्रं करोति अनन्तरं भद्रं करोति इत्येव भवति तावदेव अस्ति भद्रं करोतु भद्रं भवतु तावदेव इति स्वार्थिकप्रकरणं तद्धिताः।